अथ अष्टादशोऽध्यायः। कर्मकाण्डकथनं। नामधारक उवाच। निद्रितं मोहतं यां मे मनोऽहङ्कारघूर्णितं बोधार्कोदयबुद्धं तत्पातुमैच्छत्कथामृतम्। सिद्ध उवाच। वत्स विष्णौ प्रबुद्धोऽसि यत्तृप्तिः शृण्वतोऽपि नो मन्ये त्वयि प्रसादोऽस्ति श्रीमद्भगवतो हरेः। शृण्वेको ब्राह्मणस्तत्र त्यक्तान्यान्न प्रतिग्रहः दैवाप्तभुगृती शान्तो सक्तः कर्मपरो गृही। तत्स्त्रीः कृत्येव सस्त्रीका स्वादु भुक्त्वान्यसद्मनि लभन्ते स्वं शुकार्थांस्तद्दृष्ट्वा पतिमगर्हयत्। भोक्तुं भर्त्रा सहाहूता धनिनैकेन सैकदा पत्या कृट्कामलोभेन निषिद्धैत्यावदद्गुरुम्। दीनां कुचैलां क्षुधितां पत्या साकं धनीगृहे दाताह्वयति भोक्तुं मां पतिं बोधयनैति सः। तच्छ्रुत्वा हूयतं गच्छ भोक्तुं वध्वेत्यजोब्रवीत्। सप्राह नियमं हित्वा तथा कुर्वे त्वदाज्ञया। इत्युक्त्वा गात्तया भोक्तुं श्वक्रोडोच्छिष्टपाकतः भुञ्जन्ती ददतेन्नं सा दृष्ट्वा पत्येष शंसतत्। उत्थायोभौ ततः खिन्नौ गुरुं प्राप्य तदूचतुः। सप्राहाङ्गाद्य लब्धं ते स्त्रीः परान्न सुखं परम्। शोचेद्यच्छलितो भर्ता क्षन्तव्यो मन्तुरद्य मे तामाह श्रीगुरुरितः पत्यनुज्ञानुगा भव। विप्र उवाच। निष्ठान्यथा कृता मेद्य दुष्टयाघं कथं व्रजेत् जन्म प्रभृत्यद्य यावन्नेदृक्पापं मया कृतम्। श्रीगुरुरुवाच। माभिस्त्वय्येष दोषो न दुश्चित्तं न कुलस्त्रियाः कार्यं सातः परं नेच्छेत् तथात्तुं क्वापि नैह्यतः। कदाचिद्यस्य कस्यापि कर्माभाव उपस्थिते द्विजाभावात्तु भोक्तव्यं तत्र दोषोऽन्यथा भवेत्। विप्र उवाच। परान्नं कस्य भोक्तव्यं कस्मिन् गेहे न कुत्र वा कस्माद्दानं गृहीतव्यं निषिद्धं चापि शंस मे। श्रीगुरुरुवाच। सद्विप्रवैदिकगुरुष्वशुरस्वशिष्यमातामहालय उभो जनतो न दोषः नाचारहीनपरकर्मरता हितार्थक्षुद्रा शुचिस्वगुरुदुःखकरान्न मद्यात्। दातारमेति सततं सुकृतं तदन्न भुक्त्यास्य भोक्तुरघमेति तथाप्यमन्त्रात्। हूत्याङ्घ्रिजस्य च तथा खलु मासपुण्यं दर्शे परान्नग्रहणादपयाति भोक्तुः। कन्यालयेर्भजननोत्तरमन्नमद्याल्लक्ष्मीरपैति सततं परगेहवासात्। ग्राह्यं च दानमपि सज्जनतो ग्रहे सत् क्षेत्रादिकेन न कुहाप्यति निन्द्यदानम्। उत्तमं यज्ञशिष्टान्नं दीक्षितब्रह्मिणोरपि स्वार्थं पक्तं क्वापि नाद्यादद्याद्यज्ञार्पितं शुभं। नश्येज्जपादापदि दानदोषः स्वाचारमप्यापदनापदिष्टम्।
विविच्य विप्राः प्रचरन्ति येन क्वाप्याधिदैन्यर्न गदान् स्पृशन्ति स्वाचारहीनाः परकर्मसक्तास्ते मुत्रचात्रापि सदार्तिभाजः तस्माद्विजाचारममुं निराशीस्त्वं कर्तुमर्हस्युभयार्थदं वै। विप्र उवाच देवदेव जगन्नाथ दयाब्धे भगवन् प्रभो सद्गुरो सर्वमाचारं वक्तुमर्हसि मे हरे। श्रीगुरुरुवाच विस्तृतोऽब्धिवदाचारो मुनीनामपि दुर्ग्रहः तस्मात् सारं सद्गतिदं वक्ष्ये शाक्त्यादिसम्मतम् आचार आद्यो धर्मोऽनुःसुखदस्तुभयत्रसः श्रुतिस्मृतिपुराणोक्तचरणं विष्णुचिन्तनं श्रद्धया देशकालाप्तदानं पात्रे दया क्षमा शौचानसूया नायासा तृप्ता कार्पण्यमङ्गले सत्ता दैवी सम्पदे तल्लक्षणो धर्म उच्यते श्रैष्ठ्यं कर्माप्यते तस्मात् ततो ज्ञानं ततोऽमृतं श्रुतिस्मृतिपुराणानि धर्ममूलं श्रुतिर्वरा तद्वैरे द्वौ वृषौ श्रुत्योर्द्वैधे स्मृत्योस्तु लौकिकः वर्णाश्रमविभागोक्तो देशकालोचितो वृषः लौकिकोऽपि चतुर्वर्णैः सेवनीयः प्रयत्नतः स्वनुष्ठितादन्यधर्माद्विगुणोऽपि स्वको वरः स्वगृह्योक्तो विरुद्धोऽपि स्मार्तो ग्राह्यो द्विजातिभिः नित्यं नैमित्तिकं कर्म नातीयात् काम्यमैच्छिकं तत्यागी क्वापि न सुखी ब्रह्मीभूतमृते भवेत् प्रमादलुप्तकर्मा तु प्रायश्चित्त्या शुचिर्विना अनुतप्तं प्रयत्नाद्धि दुस्सङ्गापहृतक्रियः भजेत्सलक्षणं धर्मं श्रद्धा भक्तियुतो नरः ब्राह्मणस्तु विशेषेण यतोऽस्मै श्रैष्ठ्यमर्पितं दानादाने याजने ज्येध्ययनाध्यापने द्विजः स्नानसन्ध्याजाप्यहोमपाठयज्ञपरश्चरेत् वैदिकां तान्त्रिकां मिश्रामाद्यां वैकां चरेत् क्रियां विमलः सुमुखस्नातो द्विराचान्तो गुरुक्तिमान् त्रिकच्छीधौतसच्छुष्कद्विवासायतगोशिखः मृद्भस्मगन्धान्यतमलिप्तो दर्भकरः शुचिः पीठस्थोऽन्तर्जानुकरः प्रकुर्यात् कर्म सत्स्थले उपोषितो विना नैशं कुर्याद्यज्ञजपार्चनम् दोषो नौषधगव्येक्ष्वफलताम्बूलभक्षणे कर्म संकल्प्य कार्यं सम्पूर्णतास्येश्वरार्पणात् खेर्को यत्रैत्युद्गमास्तौ प्राक्प्रत्यक्ते ततोपराः द्युनक्तं प्रागुदग्वक्त्रो होमाद्यज्ञादिसम्मुखः सौम्यैन्द्रियैशान्यनुक्तायां दक्षाङ्गं चोपवीतता आसीनत्वं मध्यपाठो देवतीर्थमनुक्तके निवीतं कण्ठलम्ब्यार्षं दक्षां सस्थं तु पित्र्यकम् प्राचीनावीतमन्यां सस्थं सूत्रं तूपवीतकं भ्रष्टं वा त्रुटितं सूत्रं त्यक्त्वा दध्यान्नवं विधेः त्रिघ्नीकृत्य त्रिपद्याषण्णवतिस्वकरोन्वितं
स्थूलादिसूत्रं पुनस्त्रिरावृत्य नवसूत्रकम् कृत्वा त्रिवावृतं ग्रन्थिं दत्त्वा काजशिवान्नमन् प्रोक्ष्याब्लिङ्गैः पङ्क्तिवारं सावित्र्या धेहि मन्त्रवत् शश्वद्योज्याः सत्स्थिताग्निमन्त्रदर्भासनद्विजाः पिण्डादिस्थाः कुशा विप्रः प्रेतश्राद्धाच्चितानलः मन्त्रागौस्तुलसीनीचे सन्तः संशोधितो द्विजः सोङ्कारान् सर्वदा होमे स्वाहान्तान् वामहस्तहृत् आर्षच्छन्दो देवता विनियोगज्ञो मनुञ्जपेत् शूद्राहृतं द्विजक्रीतं समिद्दर्भाप्सुमाद्यसत् अफेनानुच्छिष्टहस्तनखास्पृष्टामलाम्बुसत् कुशकाशयवो क्षीरगोधूमव्रीहिकुन्दराः दूर्वामौञ्जस्तृणं दर्भा वर्षामास्वीकृताः शुभाः मूलतो ब्रह्मविष्णुईशा दर्भे सर्वेभितोमराः कर्मोत्तरान्तं प्राक्संस्थं व्यस्तं वा पित्र्यमग्निगं याम्यन्तं तद्वदास्यं च ज्ञेयोऽङ्गे वामतः क्रमः तर्जन्यल्पाधः कराग्रमध्यादिषु यथाक्रमं तीर्थं पित्र्यं कायदैवमाज्ञेयं ब्राह्ममुच्यते पितर्षि देवादानोपस्पर्शकार्यं चरेत्तु तैः वामान् वारब्धान्यपाणिः कर्माद्यान्ताम्बुदानयुक् त्वक्फलकृमिरोमोत्थं श्वेतासृक्पीतमेचकं वासोदग्धं द्विजादेः सद्धौतमस्फाटितं स्वकम् ब्राह्मे मुहूर्त उत्थाय गणेश ब्रह्मविष्णुजान् देवान् नत्वा गुरून् खेटान् गांसच्छ्लोकांश संस्मरेत् ग्रामाद् बहिस्तु नैऋत्यां सद्व्रम्बवध्वादिवर्जिते स्थलेऽम्बुदूरात् संस्थाप्य यतनासाक्षिवाक् तृणे उदङ्मुखोऽन्यथा नक्तमासीनो वस्त्रमस्तकः आर्षसूत्रं दक्षकर्णे कृत्वा मूत्रविशौत्यजेत् लिङ्गं सहाब्धिरप्स्थार्द्रधात्री मात्रमृदागुदम् त्रिर्वामोदशवारं च करः शोध्याः कराङ्घ्रयः प्रत्येकं सप्तवारं द्विगुणं वीर्येऽर्धमन्यके वर्णिवानप्रस्थभिक्षोः शौचं द्वित्रिचतुर्गुणम् अर्धार्धार्धं निशाशक्तिमार्गेष्वज्ञाबलासु तु गन्धलेपान्तावधि स्याद् गण्डूषान् वामतस्त्यजेत् द्विजो द्वादश चान्योल्पान्तर्जन्यास्यं न शोधयेत् क्षीरिकण्टकिवृक्षाम्रनिम्बापामार्गदारुणा द्वादशाङ्गुलमात्रेण द्विजोऽन्योल्पेन मन्त्रवत् शुद्धास्योऽब्गोविशा प्रातस्नायान्मध्यन्दिने मृदा भिक्षुर्व्रती त्रिकालं न चिरन्ती शिरसा सदा शीतैः शीताप्सम्पुटितोष्णकैर्वाब्लिङ्गमन्त्रितैः धाम्न्या च मनसङ्कल्पमार्ष्टितृप्त्यघहारिणो दीपाल्युत्सवमाङ्गल्याब्दाद्येभ्यङ्गं सदैच्छिकम् अनिन्द्याहेधवा भिक्ष्वोर्नेदं स्नायान्न शीतकैः
माङ्गल्येर्भोत्पत्तिपर्वक्रान्तिश्राद्धेषु नोष्णकैः स्नायाद्वान्त्यशुचिस्पर्शदुःस्वप्नरतिदुर्गमे नद्यां प्रवाहाभिमुखो वरुणं प्रार्थ्य मन्त्रवत् स्नात्वा लोड्यां वम्बुमन्त्रैः स्वमुन्मार्ज्याघमर्षणं कृत्वा स्नात्वा तर्पयित्वा जले देवान् ऋषीन् पितॄन् निष्पीड्योदग्धशंवासः शोधिताङ्गो गृहं व्रजेत् स्रवत्यात्मा सरन्ध्रोतः प्रातः स्नानं विशोधनं 3:17 चेत् सन्ध्यास्नानाग्निवर्जितः द्विजोऽपि शूद्रो शक्तश्चेन्मान्त्राद्यन्यतमं चरेत् हृद्यभौमाग्नेयमान्त्रानिलदिव्यैः शुचिर्हरेः ध्यानमृद्भस्मां मनुगो रजो वर्षात्मकाप्लवैः मेधालोलुपतारोग्यरूपतेजो यशोबलं शौर्यदुःस्वप्नहृत्यायुर्लभेत् स्नातोऽन्यथा परं स्नात्वा मृद्भस्म हुत्वाङ्गे धार्यमभ्यर्च्य चन्दनं केशवाद्यैर्द्वादशभिः सिते पक्षे सिते परैः ललाटोदरहृत्कण्ठदक्षकुक्षिभुजश्रुतिः कुक्षिदोश्रुतिपृष्ठाङ्गककुन्मूलेन कं त्विति मृद्गन्धतिलकैरङ्क्या भस्मपुण्ड्रैः षडर्णतः मृता शौचेन गन्धान्न माङ्गल्ये भस्म धारयेत् गया श्राद्धाधानपट्टप्रेतकृत्योत्तरीयकं पादुकारौप्यमुद्रानक्षौरं जीवत्पिता भजेत् रौप्यहैमी खड्गमुद्रावत्तर्जन्यल्पकाङ्गुलिः साग्रागर्भचतुर्दर्भपवित्रानामिकोऽपि वा मुक्ताङ्गुष्ठाल्पगोकर्णाकृतिहस्तेन कं त्रिभिः केशवाद्यैः प्राश्यहस्तौ द्वाभ्यां प्रक्षाल्य चाधरौ द्वाभ्यां प्रोक्ष्यास्यमेकैकात् करं पादौ शिरोपरैः आस्यं नासेक्षिणी कर्णौ नाभिं हृत्के भुजौ स्पृशेत् नासां साङ्गुष्ठतर्जन्याङ्गुष्ठे नास्यञ्च दृक्श्रुति सानामिकेन साल्पेन नाभिं करतलाग्रतः हृद्बाहून् कञ्च सर्वाभिः स्पृशेदाचमनं त्विदं त्रिभिः पीत्वा शुद्धपाणिः स्पृशेत् कर्णमसम्भवे माशमज्जनमात्राम्बुपानेथद्विरुपस्पृशेत् मूत्राद्युत्सर्गशुद्ध्यूर्ध्वं स्नाने दाने सुरार्चने प्राक्परे कर्मसन्ध्यासु सुप्ते वासो धृतौ क्षुते कासश्वासागमादानाध्ययनाशुद्धभाषणे श्मशानचत्वरगतौ पच्छौछे स्वान्ययोः कृते आचामेद्धीनसम्भाषे स्त्रीशूद्रोच्छिष्टभाषणे रक्ताश्रुपाते सुयामे जलोत्तारेऽभिवादने उच्छिष्टस्पर्शे पाने च याते कर्णं स्पृशेत्तु वा विप्रदक्षश्रुतौ देवाः पाशीनेन्द्वग्न्यपाशुगाः सन्ध्याज्ञानाद्भवेच्छूद्रः सन्ध्याहीनो शुचिर्द्विजः विना सन्ध्यावन्दनेन नाधिकारोऽन्यकर्मसु सम्यग् ब्रह्मात्र ध्यायन्ति विप्राः सन्ध्या ततः स्मृता भाढ्या बहिनार्कयुक्ता तूत्तमा मध्यमाधमा
प्रातः सन्ध्या परा तद्वत् सार्कार्को नाच भान्विता त्रिनाड्यधस्तामकृत्वा चतुर्थार्घ्यं प्रदापयेत् अध्यर्धयामादासायं सन्ध्या मध्याह्निकी स्मृता धृत्वाल्पानामिकाङ्गुष्ठैर्यतिर्वर्णी च पञ्चभिः अन्यो नासां शनैर्वायुं सव्ययापूर्य शक्तितः प्रणवव्याहृतिः सप्त गायत्रीं शिरसा सह त्रिर्जपन् कुम्भितं मन्दं दक्षनाड्या विरेचयेत् कार्योऽन्यथा सुयामोऽन्यो मूलबन्धोऽत्र सत्तमः जालन्धरोड्डियाणाख्यौ कुम्भके रेचके हितौ प्राणायामोघनिघ्नोऽयं कार्यः सर्वेषु कर्मसु ग्रामाद्बहिः स्याद्विगुणं नद्यां शतगुणं फलम् तीर्थे सहस्रं गङ्गायामनन्तं सान्ध्यकर्मजं बहिः सन्ध्यासुरापानानृतोक्त्याद्यघहारिणी सन्ध्यामुपासिष्य इति सङ्कल्प्यादाय मार्जयेत् गोकर्णाकृतिताम्रादिपात्रे वामकरेऽप्यपः वरान्तैर्नान्तैः सथान्तैः क्रमात्के पादयोर्हृदि आपोहिष्ठेति पच्छोपः प्रातर्मध्यं दिने निशि सूर्यश्चापः पुनन्त्वग्निश्चेति प्राश्यह्युपस्पृशेत् सोङ्कारव्याहृत्योङ्कारयुग्दे व्यप्सूक्ततो द्विजः मार्जयेत् प्रतिमन्त्रं के ऋतं चेति तृचान्तरे निःश्वास्याघनरं स्मृत्वा दक्षनासापुटेन तम् बहिर्निस्सार्य हस्तेऽप्सु पतितं नावलोकितं क्षिप्त्वा क्षितौ वामभाग आचम्यापूरिताञ्जलिः गोशृङ्गमात्रमुद्धृत्याञ्जलिं व्यङ्गुष्ठतर्जनीं तिष्ठन् ध्यायन् सम्मुखोऽर्कं देव्यार्घ्यं त्रिर्निवेदयेत् असावादित्यो ब्रह्मेति ध्यात्वा सिच्यप्रदक्षिणम् परीत्याचामेन्मध्याह्ने नतोऽर्घ्ये हंस इत्र्युचा जपेद्गृहाद् बहिर्द्विघ्नं त्रिघ्नं नद्यां शतं फलं गोष्ठे वनेऽग्निहोत्रे च हरहर्यग्रतोमितं काष्ठासने कीर्त्यकर्णं दौरात्म्यं पल्लवें शुके दैन्यं मृग्राव्ण्यथारोग्यं भसिते कम्बले सुखं विदैर्णेये जिने द्वैपे मोक्षः प्रज्ञायुषी कुशे व्याहृत्यास्मिन् सिद्धपद्मस्वस्तिकाद्यासनात् सुखम् उपविश्य क्षमां प्रार्थ्य भूतान्युत्सार्य भावयेत् यथाङ्गमात्मन्यात्मानं देव्या तद्रूपमेकधीः आर्षदैवतछन्दांसि स्मरन्नक्षरपूर्वकान् न्यासान् कृत्वाखिलामुद्राः प्रदर्श्य मनुदेवतां तां बालां बालादित्येति त्रिभिर्ध्यानैस्त्रिकालतः ध्यात्वा चागच्छ वरद इति तिष्ठन् समाहितः प्रागास्यो मन्त्रार्थमनुसन्दधानो जपेच्छनैः सोङ्कारव्याहृतिं देवीं छिन्नपादां स्रजां शुके मत्रकारौ मनस्त्राणौ तद्योगान्मन्त्र उच्यते
जन्मविच्छेदपापघ्नौ जपकारौ तु तद्युजा प्रोक्तो जपो हि यज्ञोऽयं सर्वयज्ञेषु तूत्तमः वाचिको सन्मानसः सन्रहस्यो मध्यमो जपः शाखारेखा शङ्खमणिप्रवालस्फटिकैर्जपे मुक्ता पद्माक्षी स्वर्णाक्षैर्दशोत्तरगुणं फलम् प्रोक्षिता स्रक्सती मेरुलङ्घने स्रक्च्युतौ जपे तन्द्र्यादौ च जपाच्छुद्धिर्देवीं नासाग्रदृग्जपेत् यतिर्जपेत् षडोङ्कारां सहस्रं चाष्टयुक्शतम् अन्योष्टाविंशतिं पङ्क्तिं नार्थार्थं तां जपेद्विजः मैत्रैः सौरैरुपस्थाय वारुणैश्चक्रमात् सदा जातवेदसे तच्छंयोस्त्रिर्नमो ब्रह्मणे इति प्रणम्य दिक्तत्पदेव विप्रान् सन्ध्यां विसृज्य च गुरुं निषण्णं प्रागास्यं सम्मुखोऽत्राभिवादयेत् कराभ्यां यथा वामान्यकर्णौ स्पृष्ट्वा पदौ गुरोः व्यस्ताभ्यां स्पृष्ट्वा शिरोङ्घ्र्योर्न्यसेत् तदभिवादनं हृद्दृग्वाक्पत्कोरुवक्षः करैर्देवान्नमेद्वरान् ज्ञानल्पानपि सद्विप्रान् पाणिभ्यां नाशुचीन्नमेत् कर्मस्थाज्ञादिहस्तान् तद्वत्स्वयं चाल्पकान् करात् उद्वाहोर्ध्वं चरेत् सायं प्रातरौपासनं स्वयं पत्नी वान्यतराग्रेण्यश्चेद्धमन्या प्रबोध्यतम् प्रादुष्कृताग्निं ध्यात्वालङ्कृत्य संस्कृत्य हौम्यकं ज्वालायां समिधं हृत्वा प्रातः सूर्याय चाग्नये सायं तूष्णीं तूभयत्र द्वितीयां जुहुयात्ततः उपतिष्ठेत् स्वर्चिताग्निः सूर्याग्निमनुभिः क्रमात् कायाभ्यां तूभयत्रात्र षष्टिधान्यमिताहुतिः पयोदध्याज्यनीवारयवव्रीह्यादिहौम्यकं गृह्यं परिचरेत् श्रौताग्नीन् वापि ज्ञात तद्वृषः नातीयाद् ब्राह्मणो यज्ञान् नित्यमासिकवार्षिकान् नाहोतीयाद्विना दानं शक्त्या दद्यात् किमप्युत भगवन्तं हरिं विष्णुं संस्मरेत् सर्वदा सकृत् संस्कृते साररेच्छन्ने स्वे गृहे निवसेद् गृही भूः पूताप्युपलिप्ता चेत् पुनर्लेपेन शुध्यति तन्नित्यं वास्तूपलिम्पेत् प्रेताद्यो लिप्तकेस्तिः कांस्यां शुकेत्र गर्ह्ये गोविशानैरृतितो गृहम् उपलिप्य स्वलङ्कार्यं रङ्गवल्यादिनान्वहं स्थाप्यं गव्यं तिलाश्चर्ममणिश्रीखण्डधेनवः त्रिसन्ध्येर्च्योमरः प्रातर्विस्तराच्चन्दनादिना मध्याह्ने निशिदीपैर्वा गोवज्जन्मान्यथा द्विजा गुर्वर्काग्न्यं वष्टधार्च गोविप्रान्यतमार्चनम् कुर्यात्तिष्येजसामीप्यं शालिग्रामे तमप्युत गुर्वाज्ञया भक्तिमान् यं पूजयेत् स प्रसीदति देवो भक्ततपो योगादृक्छत्यर्चनगौरवात् बिम्बाभिरूप्यात् सामीप्यं भक्तिरेवात्र कारणम् नाश्रद्दधानोऽधिकारी संशयात्मात्र नास्तिकः येभ्यो मातेति पुङ्गन्धं
निवार्यादाय चाखिलान् संभारानुपविश्याग्रे देवस्यापूरितं घटं दक्षभागे निधायाब्जं प्रपूज्य प्रोक्ष्य तत्स्थलम् स्वं संभारांश भूभूतशुद्धिं कृत्वा यथायथं प्राणान् प्रतिष्ठाप्य चान्तर्बहिर्मातृकया न्यसेत् तनौ देवेऽपि पुंसूक्तमन्त्रैश्चापि यथाक्रमं कराङ्घ्रियूरुकटीनाभिहृद्ग्रीवादोर्मुखाक्षिके एवं भूत्वा सुरोर्घ्यादिपात्राण्यपूरितानि च संस्थाप्येष कलां हृत्स्थामापादतलमस्तकम् ध्यात्वाञ्जलौ सुमगतां विभाव्यार्चागतां ततः प्रकल्प्यार्चां देवरूपां साक्षान्मत्वा ततोर्चयेत् सम्पूज्य पीठद्वाराशा मन्त्रतन्त्रविधानतः पुंमन्त्रैर्वाह्वानपीठपाद्यार्घ्याचमनाप्लवान् वस्त्रे सूत्रे गन्धपुष्पे धूपदीपाशनादिकं नतिप्रदक्षिणा पुष्पाञ्जलीन् भक्त्यार्पयेत् क्रमात् यजेत् पौराणिकैर्मन्त्रैस्त्रीशूद्रश्च द्विजोदितैः सम्भवे सत्याप्लवादौ दद्यात् पञ्चामृतानि च भूषाः सुभोगा गन्धोर्ध्वमशनेन्नं चतुर्विधं राजोपचारताम्बूलदक्षिणारार्तिकैः फलैः स्तोत्रैर्गीतैर्नृत्यवाद्यैस्तोषयेद्विजभोजनैः घण्टानादं चरेदादौ स्नाने धूपप्रदीपयोः दद्यादाचमनं स्नाने नैवेद्ये वस्त्रसूत्रयोः जलं प्रत्युपचारं च शङ्खां विषं विना प्लुतौ स्वारामारण्यक्रयाप्तं पुष्पं सन्मध्यमं त्वसत् तद्वच्छ्वेतारक्तकृष्णं वर्ज्यं पर्युषितं सुमं सच्छिद्रं जन्तुयुक्-शीर्णं कीटाद्यात्तं स्वयं च्युतं समलं वामहस्ताङ्घ्रिस्पृष्टं क्षालितमम्बुनि बकुलाब्जाशोकजातीदूर्वा बिल्वं शमीकुशः तुलसीकरवीरञ्च मल्लिकाशोकमुत्तमं कोविदारार्कधत्तूरशाल्मलीकुटजैर्हरिः नार्च्यो गणेशस्तुलस्या दूर्वयार्येश्वरोऽसितैः रक्तैः केतकनिम्बाद्यैर्बिल्वं श्वेतसुमं प्रियं दूर्वा गणेशस्य विष्णोस्तुलसीत्यादिसर्वशः ज्ञात्वा पुष्पाणि देयानि श्रद्धया देवतुष्टये हुत्वा पुंसूक्तेन दत्त्वा पुष्पाणि प्रार्थयेद्धरिं मन्त्रं जपेद्यथाशक्तिभक्त्या तद्गतहृद्विजः द्विजदेवाङ्घ्र्यब्जतीर्थं पेयं धार्यं च मूर्धनि चतुर्धाध्ययनं कुर्यात् स्ववृत्त्या पोष्यपोषणम् स्ववृत्त्या जीवनाभावाद् गुर्वापद्यन्यवार्तया जीवेतानिन्द्यया नैव हीनवृत्त्या कुटुम्ब्यपि कृतसन्ध्यः कृतोपस्थो जानुस्थसकुशाञ्जलिः सोङ्कारव्याहृतिं देवीं रोदसी दत्तदृग्जपेत् तां पच्छोर्धर्चशः सर्वां वेदान् साङ्गान् स्वशक्तितः तिष्ठन्नासीनो व्रजन्वा नध्यायेऽल्पं जपेत्ततः त्रिर्नमो ब्रह्मण इति तर्पयेत् साक्षताञ्जलिः
देवान् ऋषीन् तिलैः पितॄन् स्वगृह्योक्तविधानतः यज्ञादिवर्ज्यमाशौचे कर्म मानसिकं चरेत् यमाग्निपितृभे नन्दा शुक्रार्काहे जनुर्दिने माङ्गल्येब्दतदर्धार्धं विवाहव्रतचौलतः तिलैर्नैमित्तिकमृते तर्पयेन्न गृहेतुना भीष्मं माघसिताष्टम्यां दीपाल्यां तर्पयेद्यमं नित्यैर्नैमित्तिकैः श्राद्धैः सत्पुत्रः पुत्रतां व्रजेत् त्रियज्ञाढ्यं वैश्वदेवं कुर्यात् सूनापनुत्तये ध्याते कुण्डस्थापितेऽग्नौ दीप्तेन्नाद्याहुतिर्हुनेत् प्रातः सायं बलीन् दद्यात् पितृभ्योऽपि बहिर्बलिं भूताद्युद्देशतः क्षिप्त्वा काङ्क्षेदतिथिमागतम् कमप्यभ्यर्च्य शक्त्यान्नं देयमीश्वरतुष्टये साद्यान्तां वन्नं यतौ तत् स्वल्पमप्यद्रिसिन्धुवत् बलावनुद्धृतेनाद्यान्नोद्धरेच्च स्वयं बलिं नित्यं श्राद्धं चरेद्वान्नं दद्याच्च पोष्ययुक् मन्त्रवत्परिशिच्यार्द्रहस्ताङ्घ्र्यास्यो विधिङ्मुखः दक्षभागे बलीन् दत्त्वाहं वैश्वानर इत्यमुं स्मृत्वापो मन्त्रवत्प्राश्य हुतप्राणाहुतिर्ग्रसेत् धृतपात्रः प्राणमन्त्रैरजावद्भोजनं चरेत् पात्रधारणमौने तु प्राणाहुत्यूर्ध्वमैच्छिके तैजसे राजते हैमे ताम्रे जम्बाम्रचम्पके रम्भामधुककुटजपनसोदुम्बरच्छदे भोक्तव्यं मण्डलोर्ध्वस्थे विधवाव्रतिभिक्षुभिः न तैजसेऽखिलैर्वल्लीपलाशार्कवटादिषु पीठस्थोऽप्यासनारूढः प्रसृतप्रोष्ठपान्न नार्भैर्वध्वोद्वाहमृते नाद्याद्दुष्टैकपङ्क्तिगः द्वार्भस्माग्न्यस्तम्भमार्गैर्भिन्द्यात् पङ्क्तिं तु संशये नाद्यात् पाकाग्निदेवासद्गृहे सन्ध्यातिरात्रिषु पीतशेषं ग्रासशेषं रात्रिपर्युषितं विना तैलाज्यपक्वं शूद्रान्नमुदक्यादिविलोकितं केशकीटादियुक्पक्वं व्याद्युच्छिष्टं सदा त्यजेत् कुसुम्भालाभवृन्ताककोविदारवटादिकं कुस्थानोत्थानशाकादिपलाण्डुलशुनाद्यसत् सद्गोलुलायी दुग्धादिसदन्यासां तु गर्हितं कांस्ये सन्नारिकेलेक्षुरसो गव्यं च ताम्रके गुडः सदध्यार्द्रकोसन् केवलं लवणं त्वसत् श्वोदक्यापतिताद्यारश्रवणे तद्विलोकने भुक्तौ परस्परस्पर्शेनाद्यात् पङ्क्तिस्थ उत्थिते गुरून् विनोलूखलादेर्नाद्याद्यावध्वनिद्विज नष्टे दीपे न भोक्तव्यं न मूत्राद्युत्सृतौ भुजिः लेह्याद्यसद्धस्तदत्तं नोच्छिष्टं भाजने न्यसेत् ग्रसेदास्या विकारेण ग्रासा नष्टौ यतिर्वनि षोडशद्वा त्रिंशदन्यो वर्णिष्टं मधुरं द्रवम्
प्राङ्मध्ये म्लादिकठिनं तिक्ताद्यन्ते द्रवं ह्यपि सर्वं सशेषमश्नीयात् पायसाज्याब्धिजैर्विना नाद्याद्व्रताहेर्कपर्वनक्तं भूताष्टमी दिवा तलप्रसृतशाखाभिर्भुक्तं फूत्कारतोऽप्यसत् त्यक्त्वोच्छिष्टं क्षितौ मन्त्रात् पीतापोषणशेषकं कौसिक्त्वा रौरव इति मन्त्राच्छुद्धकरास्यपात् हस्तो धृष्टाम्बुसिक्त्वाक्ष्णोर्जपेच्छर्यातिमित्यपि आतापिं चेति ताम्बूलं सत्पञ्चत्र्यैकपूगयुक् साङ्गं प्राग्ब्रह्मणे दद्यान्नादोऽधवायतिः चूर्णाङ्घ्र्यग्रशिरोनं सत्पर्णं चाहोवशेषकं नयेत् पुराणमननात् ततो नक्तं कृतक्रियः स्वपेद्यामोर्ध्वं द्वियामं विष्ण्वर्पितसमक्रियः सुमुहूर्तकृते तल्पे स्तुवन्निट्सुखशाय्यहीन् त्रिसन्ध्येन स्वपेद्भूत्यां धान्येन्ह्यमरगो गृहे न श्मशानाध्ववल्मीकघोरदेश उदक्षिराः नग्नो नोर्ध्वं देवगुर्वोः प्रवासे प्राक्पदस्वपेत् कार्यानिषाद्य यामान्तं सङ्कटान्तरिता क्रिया नैषा निशीथपर्यन्तं प्रायश्चित्तं ततः परं कर्म वैगुण्यादिदोषे लोपादावपि सर्वशः प्रायश्चित्तं चरेद्विद्वान् यथा वन्नान्यथा शुचिः स्वर्क्ष्ये स्वजायां ऋतूर्ध्वं शुद्धामुपगमेद्रहः प्राक्चतुर्निश्राद्ध तत्प्राग्दिनाहोव्रतपर्वसु जन्माहाद्यष्टमीभूतमूलान्त्यपितृभेषु न कैश्चिदुक्तं दशाब्दोर्ध्वं वर्णीस्यादृतुगः सदा द्वेषादिनोपगच्छेद्यो नर्तौ सभ्रूणः प्र्युतौ यो विदेशं व्रजेद्वन्ध्यां कन्यापुत्रान्वितामृते षोडशाहमृतुः कन्या समेत्रान्हि समे सुतः भवेन्निषेकसमये यादृक्चित्तविकल्पना भ्रूणस्तद्वदतस्ताभ्यां सत्वं धार्यं हिताप्तये पितृत्राता हि सत्पुत्रः प्रायो पुत्राः पतन्त्यधः पितृतारक एकोऽपि सत्पुत्रोऽत्र ध्रुवादिवत् किं कार्यं बहुभिर्दुष्टैर्धार्तराष्ट्रशतोपमैः तारकोऽत्रैव माचारः प्रोक्तः शाक्त्यादिसम्मतः विचाराचारमादाय कर्म कुर्वन् सुखी भव उभयी सिद्धिभाजस्ते य आचारं चरन्त्यमुं स्वाचारहीना दण्ड्यास्युर्ब्राह्मणास्तु विशेषतः इति गुरुमुखलब्धं धर्ममेनं चरन् स द्विज इह सुखमिष्टं साधु भुक्त्वापमोक्षं तत उदित इहासौ तिष्यलुप्तोऽपि धर्मो विभुरपि लघुसिद्ध्यै भक्तियोगं तता न इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते कर्मयोगे सिद्धनामधारकसंवादे कर्मकाण्डकथनं नाम 18
अवधूतचिन्तन श्री गुरुदेव दत्त।